पार्थस्य जन्तोः। त्वमेका गतिर्देवि निस्तारकर्त्रे नमस्ते जगत्तारिणि त्राहि दुर्गे। अरण्ये रणे दारुणे शत्रुमध्ये जले सङ्कटे राजगेहे प्रवाते। त्वमेका गतिर्देवि निस्तारहेतुर्नमस्ते जगत्तारिणि त्राहि दुर्गे। अपारे महादुस्तरेऽत्यन्तघोरे विपत्सागरे मज्जतां देहभाजाम्। त्वमेका गतिर्देवि निस्तारनौका नमस्ते जगत्तारिणि त्राहि दुर्गे। नमश्चण्डिके चण्डदोद्दण्डलीला समुत्खण्डिता खण्डला शेषशत्रोः। त्वमेका गतिर्विघ्नसन्दोहहर्त्रे।